order. We are doing Ma'am, may I know 16th chapter, shloka number 1, first one. Ma'am, ma'am repeat it. 16 or 15? 16th. Okay. Ma'am, Uma ma'am, repeat it. I'll say the whole shlokam. Sri Bhagavan Uvacha Abhayam Sattva Samshuddhihi Jnana Yoga Vyavasthitihi Danam Damascha Yajnascha Swadhyayastapa Arjavam. Ma'am, you want to repeat or we'll go ahead? Shall I repeat? Yeah. Yes, ma'am. अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् Okay. अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्. Okay, next. Archana. Ahimsa Satyamakrodhaha. अहिंसा सत्यमक्रोधः अहिंसा सत्यमक्रोधः Yagashantirapaishunam. त्यागशान्तिरपैशुनम् अहिंसा सत्यमक्रोधः त्यागशान्तिरपैशुनम्. Good. Daya bhuteshvaloluptvam. दयाभूतेष्वलोलुप्त्वम् दयाभूतेष्वलोलुप्त्वम् Mardavam hri actually I have two versions here. What is there in your book, Archana, or somebody else? ह्रीरचापल Racha ह्रीर palam only, no? Okay. Mardavam hri मार्दवम् ह्रीरचापलम् माधवम् ह्रीरचापलम् दयाभूतेष्वलोलुप्त्वम् मार्द्वम् ह्रीरचापलम् दयाभूतेष्वलोलुप्त्वम् मार्द्वम् ह्रीरचापलम् Mardavam. Then मार्धवम् ओके दयाभूतेष्वलोलुप्त्वम् मार्धवम् ह्रीरचापलम्. okay. Litika. Tejah Kshama Dhriti Shaucham. तेजः क्षमा धृतिः शौचम् तेजः क्षमा धृतिः शौचम् Shau. Ma'am, Adroho Natimanita. अद्रोहो नातिमानिता अद्रोहो नातिमानिता Tejah Kshama Dhriti Shaucham. Adroho Natimanita. तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता तेजः क्षमा धृतिः शौचम् Shaucham. अद्रोहो Shau. Say Shaucham. शौचम् That's शौचम् correct. Now go. तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता Yeah. Bhavanti Sampadam Daivim. भवन्ति सम्पदं दैवीम् भवन्ति सम्पदं दैवीम् Abhijatasya Bharata. अभिजातस्य भारत अभिजातस्य भारत Bhavanti Sampadam Daivim. Abhijatasya Bharata. भवन्ति सम्पदं दैवीम् अभिजातस्य भारत भवन्ति सम्पदं दैवीम्
अभिजातस्य भारत. Ma'am, Okay, Uma ma'am. Yeah, ma'am, can I try the whole shloka? sure. तेजः क्षमा धृतिश्चौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत. Okay, good. Uma ma'am. Dambho darpobhimanascha दम्भोदर्पोऽभिमानश्च दम्भोदर्पोऽभिमानश्च क्रोधः पारुष्यमेव च क्रोधः पारुष्यमेव च क्रोधः पारुष्यमेव च दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च दम्भोदर्पोऽभिमानश्च क्रोधः पारुष्यमेव च दम्भोदर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य अज्ञानं चाभिजातस्य अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् पार्थसम्पदमासुरीम् अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् अर्चना दैवी सम्पद्विमोक्षाय दैवी सम्पद्विमोक्षाय दैवी सम्पद्विमोक्षाय बन्धायासुरीमता निबन्धायासुरीमता निबन्धायासुरीमता दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् मा शुचः सम्पदं दैवीम् मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव अभिजातोऽसि पाण्डव अभिजातोऽसि पाण्डव मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव. Okay, Srinivas, we are doing chapter number 16, shloka number 6th one. We are about to start the 6th one. Srinivas? Okay. Litika? Yes, ma'am, sure. Okay. Dhyau bhuta sargau lokesmin. द्यौ भूत सर्गौ लोकेऽस्मिन् द्यौ भूत सर्गौ लोकेऽस्मिन् दैव आसुर एव च दैव आसुर एव च दैव आसुर एव च द्यौ भूत सर्गौ लोकेऽस्मिन् दैव आसुर एव च द्यौ भूत सर्गौ लोकेऽस्मिन् दैव आसुर एव च
द्यौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः विस्तरशः ओके शः प्लस प्रोक्त शः दैवो विस्तरशः प्रोक्तः दैवो विष्टरः प्रोक्त विस्तरशः प्रोक्तः शा दैवो विस्तरशः प्रोक्तः दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु आसुरं पार्थ मे शृणु आसुरं पार्थ मे शृणु दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु Okay, next. Srinivas, you want to chant? Yes. Okay. Pravrittincha nivrittincha. pravrittim. Shall I? Yeah, Srinivas can go next. Yes, ma'am, go ahead. Okay. Pravrittim cha nivrittim cha pravrittim cha nivrittim cha Janana vidurasuraha. janana vidurasuraha Pravrittincha nivrittincha. Janana vidurasuraha. pravrittim cha nivrittim cha janana vidurasuraha pravrittim cha nivrittim cha janana vidurasuraha न शौचन्नापि चाचारः न शौचं नापि चाचारः न शौचं नापि चाचारः न सत्यं तेषु विद्यते न सत्यं तेषु विद्यते न सत्यं तेषु विद्यते न शौचं नापि चाचारः न सत्यं तेषु विद्यते न शौचं नापि चाचारः न सत्यं तेषु विद्यते न शौचं नापि चाचारः न सत्यं तेषु विद्यते ओके श्रीनिवास असत्यमप्रतिष्ठन्ते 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 जगदाहुरनीश्वरम् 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 असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतम् अपरस्परसम्भूतम् किमन्यत् कामहैतुकम् किमन्यत् कामहैतुकम् अपरस्परसम्भूतम् किमन्यत् कामहैतुकम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्
अर्चना एतां दृष्टिमवष्टभ्य एतान् दृष्टिमवष्टभ्य मवष्टभ्य नष्टात्मानोऽल्पबुद्धयः नष्टात्मानोऽल्पबुद्धयः एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः Okay. एतान् दृष्टिमवष्टभ्यः. Okay. After tabhyah, I have to say, right? I don't have visargam. Okay. Okay. tabhya. Visargam is there for me. That's why I'm asking. Okay, okay. Okay. एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः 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 क्षयाय जगतो हिताः क्षयाय जगतो हिताः क्षयाय जगतो हिताः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः. ओके रितिका काममाश्रित्य दुष्पूरम् काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः दम्भमानमदान्विताः काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः मोहाद् गृहीत्वा sadgrahan. So we can't say sadag, okay? Sad because there's a small dash no below the. So sad only. We have to stop at sad. Likewise, mohad, stop. Mohad grihitva sadgrahan. मोहाद् गृहीत्वा सद्ग्राहान् मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः प्रवर्तन्ते शुचिव्रताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः. ओके श्रीनिवास चिन्तामपरिमेयाञ्च श्रीनिवास ओके उमा मैम चिन्तामपरिमेयाञ्च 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 प्रलयान्तामुपाश्रिताः
प्रलयान्तामुपाश्रिताः प्रलयान्तामुपाश्रिताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः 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 एतावदिति निश्चिताः एतावदिति निश्चिताः एतावदिति निश्चिताः कामोपभोगपरमाः एतावदिति निश्चिताः कामोपभोगपरमाः एतावदिति निश्चिताः कामोपभोगपरमाः एतावदिति निश्चिताः Okay, Srinivas. Yes, ma'am. Okay. आशापाशशतैर्बद्धाः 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 कामक्रोधपरायणाः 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 आशापाशशतैर्बद्धाः कामक्रोधपरायणाः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् ईहन्ते कामभोगार्थम् ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् अन्यायेनार्धसञ्चयान् अन्यायेनार्धसञ्चयान् ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् ईहन्ते भोगार्थम् भोगार्थम् right भोगार्थम् या ईहन्ते कामभोगार्थम् अन्यायेनार्धसञ्चयान् ईहन्ते कामभोगार्थम् अन्यायेनार्धसञ्चयान् Uma ma'am. Uma, whose turn? Sorry. Archana, I think. Idamadhyamaya labdham. idamadyamaya labdham. Okay, labdham. Idamayyamaya labdham. Yeah. Imam prapsye manoratham. Imam okay. Imam prapsye. Okay. Imam prapsye manoratham. Imam prapsye manoratham. Idamadhyamaya labdham. Imam prapsye manoratham. Idamadhyamaya labdham. Imam prapsye manoratham. Idamastidamapi me. Idamastidamapi me. Idamastidamapi me. Bhavishyati punardhanam. Bhavishyati punardhanam. Bhavishyati punardhanam. Idamastidamapi me.
भविष्यति पुनर्धनम् इदमस्तीदमपि मे भविष्यति पुनर्धनम्. Okay. Litika. Asau maya hatah shatruh. असौ मया हतः शत्रुः असौ मया हतः शत्रुः Hatash. Ta plus sha. Tash. Hatash. असौ मया हतः शत्रुः Ha. Correct. Hanishye chaparaanapi. अनिष्ये चापरानपि हनिष्ये चापरानपि Asau maya hatah shatruh. Hanishye chaparaanapi. असौ मया हतः शत्रुः हनिष्ये चापरानपि असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी. ईश्वरोऽहमहं भोगी ईश्वरोऽहमहं भोगी सिद्धोऽहं सिद्धोऽहं बलवान् सुखी. सिद्धोऽहं बलवान् सुखी सिद्धोऽहं बलवान् सुखी ईश्वरोऽहमहं भोगी. सिद्धोऽहं बलवान् सुखी. ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी Okay, next. Uma ma'am. आढ्योऽभिजनवा आढ्योऽभिजनवानस्मि. आढ्योऽभिजनवानस्मि आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया. कोऽन्योऽस्ति सदृशो मया कोऽन्योऽस्ति सदृशो मया आढ्योऽभिजनवानस्मि. कोऽन्योऽस्ति सदृशो मया. आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्ये. यक्ष्ये दास्यामि मोदिष्ये यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः. इत्यज्ञानविमोहिताः इत्यज्ञानविमोहिताः यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः. यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः श्रीनिवास. अनेकचित्तविभ्रान्ताः. अनेकचित्तविभ्रान्ताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः. मोहजालसमावृताः मोहजालसमावृताः अनेकचित्तविभ्रान्ताः. मोहजालसमावृताः. अनेकचित्तविभ्रान्ताः मोहजालसमावृताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः
प्रसक्ताः कामभोगेषु प्रसक्ताः कामभोगेषु प्रसक्ताः कामभोगेषु next word is patanti, right? Patanti. Yes. Okay. Patanti narakeshu chau. पतन्ति नरकेषु च पतन्ति नरकेषु च प्रसक्ताः कामभोगेषु पतन्ति नरकेषु चौ. प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च अर्चन आत्मसंभाविताः स्तब्धाः. आत्मसंभावितास् आत्म ओके ओके आत्मसंभावितास् सप्ता stab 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 s स्तब्धा sa ta and ba. ओके स्तब्धा ओके आत्मसंभाविता स्तब्धा Okay. धनमानमदान्विताः. धनमानमदान्विताः धनमानमदान्विताः आत्मसंभाविताः स्तब्धाः. धनमानमदान्विताः. आत्मसंभाविधाः स्तब्धाः धनमानमदान्विताः आत्मसंभाविधाः स्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते. यजन्ते नाम यज्ञैस्ते यजन्ते नाम यज्ञैस्ते दम्भेनाविधि पूर्वकम्. दम्भेनाविधिपूर्वकम् दम्भेनाविधिपूर्वकम् यजन्ते. Yeah, good. यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् Okay, next. Litika. अहङ्कारं बलं दर्पम्. अहङ्कारं बलं दर्पम् अहङ्कारं बलं दर्पम् कामं क्रोधं च संश्रिताः. कामं क्रोधं च संश्रिताः कामं क्रोधं च संश्रिताः अहङ्कारं बलं दर्पं काम sorry कामं क्रोधं च संश्रिताः. अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु मामात्मपरहेदेषु मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः. प्रद्विषन्तोऽभ्यसूयकाः प्रद्विषन्तोऽभ्यसूयकाः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः. मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः Okay. तानहं
द्विशतः क्रूरान्, right? Krura. हाँ, तानहं द्विशतः क्रूरान्. तानहं द्विशतः क्रूरान्. Crew is long. Krooran. So it is Rasva, madam. It is not Dirgha in my book. Is it? In my book, it's Dheergam. Okay, and then I'll change it. How about fathers? Archana, Srinivas? Is it Kruran. It's crew. okay? Krooran. Okay, fine. Dirgham it is. Yeah. Okay. Dheergam. Okay. तानहं द्विशतः क्रूरान्. तानहं द्विशतः क्रूरान्. संसारेषु नराधमान्. संसारेषु नराधमान्. संसारेषु नराधमान्. तानहं द्विशतः क्रूरान्. संसारेषु नराधमान्. तानहं द्विशतः क्रूरान्. संसारेषु नराधमान्. तानहं द्विशतः क्रूरान्. संसारेषु नराधमान्. क्षिपां यजस्त्रमशुभान्. क्षिपां यजस्त्रमशुभान्. क्षिपां यजस्त्रमशुभान्. आसुरीष्वेव योनिषु. आसुरीष्वेव योनिषु. आसुरीष्वेव योनिषु. क्षिपां यजस्त्रमशुभान्. आसुरीष्वेव योनिषु. क्षिपां यजस्त्रमशुभान्. आसुरीष्वेव योनिषु. क्षिपां यजस्त्रमशुभान्. आसुरीष्वेव योनिषु. So, ma'am, Ashubhan we are saying, that's correct, because we are pausing, right? That's why. Yeah. But some chanting, no, they'll say the whole line together. So they may not say Ashubhan, they'll say Ashubhan. They'll just linger and go ahead. Ashubhan, Asuri, Shveva. So some places they say Ashur, they'll leave a in there. But Can you chant like this, ma'am? Please. Shipam, yeah, go ahead, ma'am. Yeah. No, please you chant, then I'll repeat. Okay. Kshipam yajastramashubhan asurishveva yonishu. Just linger over it. That's it. Okay, okay. Because it's actually not na. It's na plus that halant, no? Yes. So if you're stopping, we'll say ashura. Mashubhan. Ashubhan. Then we can pause and go ahead. But some places they want to say it together, even though they're splitting. Actually, it doesn't make sense. They should not have split it, right? It should have been Mashubha Nasurishveva. That way, if we don't split, then we don't have to. Some places what they do, they split and they don't want to pause. They don't want to pause also. Yeah. Yeah, I understood. Yeah. Right. I'll repeat it once. No. Yeah, it's good. Yeah, repeat now. Yeah. Kshipam yajastramashubhan asurishveva yonishu. Was it correct? Yes, ma'am. Correct. Yeah. It's good to know all the techniques. Yes. People who don't know, they might think, okay, have we learned it wrong, or are we chanting it wrong? There'll be many doubts, but good to know basics. Yes. Good. Next, Srinivas. Asurim yonima pannaha. Asurim yonimapanna. Asurim yonimapanna. Dha janmani janmani. Mudha janmani janmani. Mudha janmani janmani. Asurim yonima pannaha. Mudha janmani janmani. Asurim yonimapannaha. Mudha janmani janmani.
आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि. Ma'am, I don't Mama. visarga after. I thought as much. In my book, Visargam is there. I don't know. There are, I mean, I don't know. In placement of Visargams doesn't seem to be right in my book. So we'll go by whatever is there in your book. Okay, I've removed it. I Mama. don't have any book actually. I have taken it from online only. So Oh, online. My book, I think Visargam. I have still not understood that rule actually. Try to explain. Sometimes when we split, there is a Visargam. Sometimes there is no Visargam. There should be some reasoning behind that. When I understand, I will share it. If you, yeah. in the meantime, if you all uh, get to know about it, let me know. Mama prapyeva kaunteya. मामप्राप्येव कौन्तेय मामप्राप्येव कौन्तेय Tato yantyadhamang gatim. ततो यान्त्यधमां गतिम् ततो यान्त्यधमां गतिम्. So na and ta together, both are half, so it will be longer. Yantya. Tato yantyadhamang gatim. ततो यान्त्यधमां गतिम्. Yeah. One more thing. Prapyeva Is kaunteya. Sorry. Prapyeva you are saying, right? Ma Prapyeva. prapyeva. Yeah. Prapyeva is there. Prapyeva, it should be long or short? Prapyeva. Ye Is is there? long, va is short. But prap will be longer. See, pra is itself long. Plus there Yeah. is one ip also. So it should be longer. Mama prapyeva kaunteya. Kaunteya again. Kaunteya. We're spending more time there. Yeah. My It's question all is adjusting the timing. Yeah. my question is Prapyaiva or Prapyeva? Oh yeah. In here it is yaiva only. Yaiva only, right? Because prapya plus yeva. Okay. That's the split. So here it's sometimes we hold, and when we proceed, right, we don't include what we held. Sometimes it's included in both the parts. Okay. What I meant was Janmani. The previous line, it's Janmani. We don't say Jan Namani, right? Yeah. So sometimes we do that. Yeah, in this case, it's Yaiva only. Yaiva. Mama prapyeva kaunteya. मामप्राप्येव कौन्तेय ततो यान्त्यधमां गतिम्. मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम्. That was correct. Dhamangatim. That was correct. Trividham, Archana. Trividham narakasyedam. त्रिविधन्नरगस्येतन् त्रिविधन्नरगस्येतन् Dam, no? दम् ओके Narakasyedam. ओके Trividhan narakasyedam. Yeah. ओके त्रिविधन्नरगस्येदम् त्रिविधन्नरगस्येदम् Dvaram nashanamaatmanaha. द्वारं नाशनमात्मनः द्वारं नाशनमात्मनः त्रिविधन्नरकस्येदं द्वारं नाशनमात्मनः. त्रिविधन्ना ओके त्रिविधन्नरकस्येदं द्वारं नाशनमात्मनः त्रिविधन्नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः. कामक्रोधस्तथा लोभः कामस्क्रोध तथा लोभः तस्मादेतत्त्रयं त्यजेत्.
तस्मादे तत्र त्यन् Okay. त्यजेत. Okay. तस्माते तत्र यं त्यजेत. तस्मादे तत्र यं त्यजेत. So Anuswara rule, you can say yan tyajet also. Okay. Oh, Yam yam tyajet or okay. yantar. Kamah krodhastatha lobhaha tasmade tatra yantyajet. Kamah sorry ma'am. Kamah krodhastha lobhaha tasmade tantra yantyajet. Kamah krodhastha lobhaha tasmade tantra. Okay. Tasmate tatra yantyajet. There is too much so that's I confusing. know, I know. Kamah Niti- krodhastat. Okay. Kamah krodhastata lobhaha tasmade tatra yantyajet. Correct. Litika. Yetairvimuktah kaunteya. एतैर्विमुक्तः कौन्तेय एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः तमोद्वारैस्ति Ma'am, can you repeat? तमोद्वारैस्त्रिभिर्नरः. तमोद्वारैस्त्रिभिर्नरः तमोद्वारैस्त्रिभिर्नरः एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः. एतैर्विमुक्तः कौन्तेय तमोद्वारैः one second तमोद्वारैस्त्रिभिर्नरः एतैः विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः. आचरत्यात्मनः श्रेयः आचरत्यात्मनः श्रेयः ततो याति परां गतिम्. ततो यान्ति परागतिम् ततो याति परां गतिम् ओके. आचरत्यात्मनः श्रेयः ततो याति परां गतिम्. आचरत्यात्मनः श्रेयः ततो याति परां गतिम् आचरत्यात्मनः श्रेयः ततो याति परां गतिम्. Ma'am, Yeah, we have to Ma'am, leave. I have class, ma'am. Okay, bye. See you tomorrow. Thank you, ma'am. Ma'am. Yes, शास्त्रविधिमुत्सृज्य यः शास्त्रविधिमुत्सृज्य यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः वर्तते कामकारतः वर्तते कामकारतः यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न स सिद्धिमवाप्नोति न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिम् न सुखं न पराङ्गतिम् न सुखं न पराङ्गतिम् न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिम्
न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिम् न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिम्. Okay, Archana, last one. Tasmachastram pramanante. तस्मात् शास्त्रं प्रमाणं ते तस्मात् शास्त्रं प्रमाणं ते Karyakaryavyavasthitau. कार्याकार्यव्यवस्थितौ कार्याकार्यव्यवस्थितौ तस्मात् शास्त्रं ओके तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ. ज्ञात्वा शास्त्रविधानोक्तम्. ज्ञात्वा शास्त्रविधानोक्तम् ज्ञात्वा शास्त्रविधानोक्तम् कर्म कर्तुमिहार्हसि. कर्म कर्तुमिहार्हसि कर्म कर्तुमिहार्हसि ज्ञात्वा शास्त्रविधानोक्तम् कर्म कर्तुमिहार्हसि ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि. So this yoga is called Daiva Sura Sampad Vibhaga Yogo Nama. You want to chant that? Yes, ma'am. Yeah. Om Tat Sat Iti Srimad-Bhagavad-Gitasu Upanishadsu Brahma Vidyayam Yoga Shastre Sri Krishnarjuna Samvade Daivasura Sampad Vibhog Daivasura Sampad Vibhaga Yogo Nama Shodashodhyayaha. Oh, Correct, good. ma'am? Okay. Yeah, correct. Okay, so we'll end it. Tomorrow the next chapter is also small, so we'll try to complete it tomorrow. And next week we'll do the last one. Okay, last one is pretty long. Maybe it will take us 2 Seven, sessions, 2 or I think maybe 7, 3. 70 Yeah, slokas. yeah. Okay. We'll stop here. Kayena vacha manasendriyairbha buddhyatmana va prakrite svabhavat karomi yat sakalam parasmai narayana samarpayami. Thank you. See you all tomorrow. Bye. Thank you. Thank Bye, Bye, ma'am. bye. Bye.